ॐ गणेशाय नमः। ॐ श्रीमात्रे नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। बिन्दुत्रिकोणवसुकोणदशारयुग्म मन्वस्त्रनागदळ षोडश पत्रयुक्तम् वृत्तत्रयं च धरणीसदनत्रयं च श्रीचक्रराज उदित परदेवतायाः श्रीचक्रराज उदित परदेवतायाः भूमौ स्खलितपादानां भूमिरेवावलम्बनम् त्वयि जातापराधानां त्वमेव चरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहरविरिञ्जादिभिरपि प्रणम्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरः संशुद्ध्यैनं भजति पसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबक मकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यपाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरानारी भूत्वा पुररिपुमपि शोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयन लेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता। धनुर्पौष्पं मौर्वे मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरदायो धन रथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपागाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभ कुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपेतधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका
सुधा सिन्धोर्मध्ये सुरविटपिबाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चितानन्दलहरी महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतम् आकाशमुपरि मनो अपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सह रहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसानाय महसः अवाप्य स्वां भूमिं भुजगनिभम् अध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत्वसुदलकलास्रत्रिवलय त्रिरेकाभिः तव चरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरुञ्चि प्रभृतयः यदा लोकौ सूक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि कीर्ष्यसायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडं तव पागालोके पतितमनुधावन्ति शतशः गलत्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात् त्रुट्यत्काञ्चयः विगलितदुकूला युवतयाः श्रितौ 50-50 हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि चतुष्षष्टिरिति ये मयूखाः तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धा शशियुधजटाजूट मकुटा वरत्रासत्राण स्फटिकघटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सतां सन्निधदते मधुक्षीरद्राक्षा मधुरीनाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कदाचित्तरुणामेव भवति विरुचिः प्रेयस्याः तरुणतरशृङ्गारलहरी कभीराक्भिः वाक्भिः विदधति सताः भ्रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिला भङ्गरुचिभिः वशिन्याद्याभिः त्वां सहजनन्ये संचिन्तयति यः
सकर्ता काव्यानां भवति महता भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोद मधुरैः तनुच्चायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वी अरुणिमणिमग्नां स्मरति यः भवन्तस्यत्रस्य वनहरिण शालीन नयनाः सहोर्वश्यावश्याः कति न गीर्वाण गणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तददयाः हरार्धं ध्यायेद्यः हरमहिषिते मन्मथकलां स सत्यः संशोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशो भ्रमयति रविन्दुस्तनयुगा किरन्तीमङ्गेभ्यः किरणनिकुरुम्भ अमृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लिष्ठान् दिष्ट्या सुखयति सुधाधार सिरयाः तटिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमानन्द लहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणां यदि स्तोतुं माञ्चन् कथयति भवानि त्वं इति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजित पदाम् त्वया हृत्वा वामं वपुः अपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वरूपं सकलमरुणाभं त्रिनयनं कुचाभ्यां मानम्रं कुटिलशशिचूडाल मकुटं जगत्सूते धाता हरिरवतिरुद्रः शपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदितमनुगृह्णादि च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता हेते शश्वन् मुकुलितकरो तं स मकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं
विनाशं कीनाशः भजति धनदो याति निधनं वितन्द्री माहेन्द्री विदतिरपि सम्मीलितदृशाः महासंहारे अस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गते प्रादक्षिण्यक्रमणम् अशनाद्याहुति विधिः प्रणामः संवेशः सुखमखिलम् आत्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयचरा मृत्युहरिणीं पिपत्यन्ते विश्वे विधिशतमखाद्य दिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोः तन्मूलं तव जननी ताटङ्क महिमा किरीटं वैरिञ्चं परिहरपुरः कैडबबितः कठोरे काठीरे स्खलसि जहि जम्भारि मकुटम् प्रणम्रे श्वेतेषु प्रसभम् उपयातस्य भवनं भवस्य अभ्युत्थाने तव परिजनोक्तिः विजयते स्वदेहोद्भूताभिः घृणिभिः अणिमाद्याभिः अभितः निषेवे नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं त्रिनयतो महासंवर्ताग्निः विरचयति नीराञ्जनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितः तत्तसिद्धिप्रसव परतन्त्रैः पशुपतिः पुनस्तव निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलम् अवातीतरदिदम् शिवशक्तिकामः क्षितिरत रविशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिः अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननी नामावयवताम् स्मरं योनिं लक्ष्मीं हृदयमिदमादो तव मनोः निधायैके नित्ये निरवधि महाभोग रसिकाः भजन्ति त्वां चिन्तामणिगुण निबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृत धाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानं मनघम् अधः शेषः शेषीत्ययम् उभयसाधारणतया स्थिरः सम्बन्धो वां समरस परानन्द परयोः
मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वं मापः त्वं भूमिः त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवती भावेन बिभृशे तवाज्ञां चक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परिचतायम् आराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके आलोके निवसतिः भालोक भुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमान व्यवसितां ययोः कान्त्यायान्त्याः शशिकिरणसारोप्य सरणे विदूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलितसंवित्कमल मकरन्दैक रसिकं भजेऽहं सत्त्वन्तं किमपि महतां मानसचरं यदालापादष्टादश गुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलम् आत्मयपयैव तव स्वाधिष्ठाने हुतवहम् अधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयात्राया दृष्टिः शिशिरम् उपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्ति स्फुरणया स्फुरत्नानारत्नाभरण परिणद्येन्द्र धनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिम् उत्तिष्य दयया सनाथाभ्यां जज्ञे जनकजननीं जगदितं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं तैहैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणशबलं चन्द्रशकलं धनुः शौनासीरं किमति न निभत्नाति धिषणां धुनोतिध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धश्लष्णं चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजम् उपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटी विटपिना तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहः स्त्रोतः सरणिरिव सीमन्तः सरणिः
वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरत्विषां वृन्दैः बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभस्सश्रीभिः अलकैः पारीतं द्रे वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ मान्यन्ति स्मरदहनचक्षुः मधुलिह ललाटं लावण्यद्युतिविमलम् आभाति तव यद् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय चमितः सुधालेपस्यूतिः परिणमति रागा हिमकरः भ्रुवो भुक्ने किञ्चित् भुवनभयभङ्ग व्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनोर्मन्ये सौव्येदरकर गृहीतं रतिपते प्रकोष्ठे मुष्ठौ च स्थगयति निगूढान्तरमुमे अहह सूते सौव्यं तव नयनमर्कात्मतकया त्रियामा वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोः अन्तरचरी विशाला कल्याणी स्फुटरुचिः अयोध्या कुवलयैः कृपाधारा किमपि मधुरा आभोगवतिका अवन्तितृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबक मकरन्धैक रसिकम् कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसा स्वादतरलौ असूयात् संसर्गात् अलिकनयनं किञ्चित् तरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिव्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेरेते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतैव पक्ष्माणि ददति पुराम्भे तुच्चित्तप्रशम रसवित्रावणपले इमे नेत्रा गोत्राधरपदि कुलोतुं सकलिके तवाकर्णाकृष्ट स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति तन्नेत्रत्रितयमिदम् ईशान्नदयिते ये पुनः स्रष्टुं देवान् द्रोहिणः हरिपुत्रान्
उपरतात् रजसत्त्वं भिप्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिः पराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थानामुपनयसि सम्भेदम् अनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषा जातं जगदिदम् अशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निवीयन्ते तोये नियतमनिमेषाः शफरिकाः इयं च श्रीभक्तच्छद पुटकवाटम् कुवलयं जहाति प्रत्युष्ये निशि च विघटय्य प्रविशति दृशाध्रादीयस्य दरदलितनीलोत्पलरुचा दवीयां संलीनं स्नपय कृपया मामपि शिवे ये अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः आरालं ते पालियुगलम् अगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्ड कुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसम् अपाङ्गव्यासङ्गो दिशति शरसन्धान धिषणा स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगळम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरतम् यमारुह्य द्रुह्यति अवनिरथम् अर्केन्दुचरणं महावीरो मारः प्रमथपतये सजितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलकाभ्याम् अविरलं चमत्कारश्लाघात् चलितशिरसः कुण्डलगणो जनत्कारैः तारैः प्रतिवचनमाचष्टैव ते हसौ नाशावंशः तुहिनगिरिवंशः ध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकम् उचितं वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्यायत्तासां बहिरपि समुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुधति दन्तच्छदरुचे प्रवेक्षे सादृश्यं जनयतु फलं वितृमलता न बिम्बं त्वद्बिम्बं प्रतिफलनरागातरुणितं तुला अध्यारोढुं कथमिव विलज्येत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अधिरसतया चञ्जुजटिमा अधस्ते सीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्ची कदिया अविश्रान्तं पत्युः गुणगणकताम्रेडन जपा पुष्पच्छाया
तव जननी जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्च विमये सरस्वत्या मूर्तिः परिणमति माणिक्य वपुषा रणे जित्वा दैत्यान् अपहृत शिरस्त्रैः कवचिभिः निवृतैः चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूर शकलाविलीयन्ते मातस्तव वदनताम्बूल कबलाः विपञ्च गायन्ति विविधम् अपदानं पशुपतेः त्वयारप्ते वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैरपलपिततन्त्रे कलरवां निजां वीणां वाणीनिचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरिश्रीनोदस्तं मुहुर्धनपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथं कारं ब्रूमः तव चुबुकमौपम्य रहितं भुजाश्लेषा नित्यं पुरदमयितुः कण्ठकवती तव ग्रीवा धत्ते मुखकमलनालं श्रियमियं स्वतश्वेताकाला गुरुबहुल जम्बाल मलिना मृणालीलालित्यं वहति यददोहारलरिका गले रेखास्तिस्त्रो गतिगमकगीतैक निपुणे विवाहव्यानद प्रगुणगुणसंख्या प्रतिभुवः विराजन्ते नानाविध मधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीमृत्वीनां तव भुजलतानां चतुष्टृणां चतुर्भिः सौन्दर्यं सरसिजभवः स्तौति वदनैः नखेभ्यः सन्द्रस्यन् प्रथममथनान् अन्धकरिपो चतुर्णां शीर्षाणां समम् अभयहस्तार्प नदीया नखानामुद्यौतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे क्वयाचित्वा साम्यं भजतु कलया हन्तकमलम् यदक्रीड लक्ष्मी चरणतललाक्षारसचनं समं देवी स्कन्द विपवदनपीतं स्तनयुगं तवेदं नखेदं हरतु सततं प्रस्नुतमुखं यदालोक्य आशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अवदितवधू सङ्गरसिकौ कुमारावध्यापि द्विरतवदनक्रौञ्चदलनौ
वहत्यम्बस्तम्भेन मदनुज कुम्भप्रकृतिभिः समारब्धा मुक्तामणिभिः अमला हारलतिका कुजा भोगो बिम्बाधर रुचिभिः यन्तः शबलिता प्रदाभव्यामिश्रां पुरदमयितुः कीर्तिमेव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयःपारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशु आस्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयकवयिता हरक्रोधज्वालावालिभिः हवनीडेन वपुषा गभीरे तेनाभिसरसि ऋतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननी रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चिज्जननी तव यद्भाति सुधियां विमर्तादन्योन्यं कुचकलशयोः अन्तरगतं तनुभूतं व्योम प्रविशि दिवनाभिं कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रते लीलागारं किमपि तव नाभि गिरिसुते ये पिलत्वारं स्वित्तेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमोन्मूर्तेः नारीः तिलकक्षणकैः त्रुट्यत्किव चिरं ते मध्यस्य त्रुटिततडिनी तीरतरुणा समावस्थास्थिम्नो भवतु कुशलं शैलदनये कुचौ सध्यत्स्विध्यत्तटघटित कूर्पासविदुरौ कषन्तौ दोर्मूले कनककशाबौ कलयता तव त्रातुम्बङ्गातलमिति वलग्नं वनुभुवा हृदानन्दं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं श्रीधरपतिः पार्वती निजात्नितम्बात् आचित्य त्वयि हरणरूपेण निददेः हतस्ते विस्तीर्णो गुरुरयं शेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदली काण्डपटिलीः उभाभ्यामुरुभ्याम् उभयमपि निर्जित्य भवति सुवृताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विदग्ने जानुभ्यां निबुधकरे कुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निशङ्गौ जङ्गेते विषमविशखो बाढम् अकृत यदग्रे दृश्यन्ते
दशशरफलाः पादयुगळे नखाग्रच्छत्मानः सुरमकुटशाणैक निशिताः श्रुतीनामूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणो ययोः पात्यं पातः पशुपतिजटाजूटदडिनी ययोः लाक्षालक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवदनकिङ्केलितरवे मृषा कृत्वा गोत्रस्खलनम् अथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवथा तुलाकोटिक्वाणैः किलिकिलितम् ईशानरिपुणा हिमाने हन्तव्यं हिमगिरिनिवासैक चतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयीनां सरोजं त्वत्पादौ जननि जयतिश्चित्रमिह किं पदं ते कीर्तीनां प्रपदम् अपनं देवीं विपदां कथं नीतं सत्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरबिदा यदा दायज्ञस्तं दृशदि दयमानेन मनसा नखैनार्कस्त्रीणां करकमलसङ्कोच शशिभिः तरूणां दिव्यानां हसतैव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशम् अह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसृदृशीम् अमन्तं सौन्दर्य प्रकरमकरन्दं विकरति तवास्मिन् मन्दार स्तबकशुभके यातु चरणे नमच्चन्मच्चीवः करणचरणः षच्चरणताम् पदन्यासक्रीडां परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अधस्तेषां शिक्षां सुभगमणिमञ्जीररणितच्छलान् आचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रिहीण हरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया घटित कपटप्रच्छदपडः त्वदीयानाभासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् हरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषा भाचित्ते दृशुदुपलशोभा कुचतटे वृषं तन्वी मध्ये
भृतुरुरसिजारोह विषये जगत्रातुं शम्भो जयति करुणाया काची तरुणा कलङ्ककस्तूरे रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरगदकरण्डं निबिडितम् आदस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिड्यति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकर्णानामसुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिं मतुलां तव त्वारोपान्तस्थितिभिः अणिमाद्याभिः अमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रेयो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामजरमे कुचाभ्यामासङ्गः पुरवक तरोरपि असुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरेः पत्नीं पद्मां हरसहचरीम् अद्रितनयां तुरीयकापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषीः कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थे तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसता ताम्बूलरसता सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोत्पल जललवैः अर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्विस्तव जननि वाचां स्तुतिरियं स्तुतिरियं स्तुतिरियम्